नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशतम् नादना शरीरदाहवम् कृष्णलाळन आह्लादौ व्रजेश्वरशौरिवचो निशम्य समाव्रजन्नध्वनिबीदचेताः निःपिष्टनिःशेषतरुन्निरीक्ष्य कञ्चित्पदार्थम् शरणम् गतस्त्वाम् निशम्यगोपी वचनादुदन्तम् सर्वेऽपि गोभावयविस्मयान्दाः त्वत्पादिदम् गोरपिशाच देहम् देहुर्विदूरेदकुठारकृत्तम् तुत्पीदपूदस्तनदच्छरीरात् समुच्चनुन्नच्छदरोहि धूमः शङ्गामथा दाहरवक्किमेषः किम् चान्दनो गौर्गुलवो दवेति मदङ्गसङ्गस्य फलम् न दूरे क्षणेन स्यात् इत्युल्लभन् वल्लवतल्लजेभ्यः तुम् पूदनामातनुधा सुगन्धिम् चित्रम् पिशाच्या नहदः कुमारः चित्रम् पुरैवा खदिशौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुकालो दिने दिनेद प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रचोऽयम् भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेचे गृहेषु ते कोमलरूपहास मिदः कदा सङ्कुलिधा कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागधाः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मिदम् कृदम् माम् प्रतिवत्सकेन हे हे हि माम् इत्युपसार्यपाणि किम् किम् न कृधम् वधूभिः भवद्वप् स्पर्शनकौतुकेन कराकरम् गो भवधूजनेन नीतस्त्वमाथाम्र सरोचमाला व्यानम् विलोलम्बतुलामलासीः निपाययन्ती स्तनमङ्गगम्थाम् विलोगयन्ती वदनम् हसन्ती दशाम् यशोदा हद माम् न वेचि स तथादृश पाहि हरे नारायणा अखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा गोविन्दा हरे कृष्णा गुरुवायुरप्पा Narayana! Narayana! Narayana!